श्रीगुरुभ्यो नमः। स्वागतं सर्वेभ्यः। पूर्वस्मिन् पाठे अस्माभिः काव्यस्यात्मा स एवार्थः तथा चादिकवेः पुरा क्रौञ्चद्वन्द्ववियोगोत्थः शोकश्लोकत्वमागतः इत्यस्य पद्यस्य पदार्थः दृष्टः। इदानीम् आदिकवेः शोकः श्लोकत्वमागतः इत्यस्य भागस्य व्याख्यानं पश्यामः। वाल्मीकिरामायणस्य इदं पद्यम् आदिमं पद्यं मा निषादप्रतिष्ठां त्वमगमः शाश्वती समाः इत्येतत्। अस्य पद्यस्य विषये एव आनन्दवर्धनेन विवेचनं कृतमस्ति। लौकिकवाङ्मये आदिकाव्यम् इति उच्यते वाल्मीकिरामायणम्। एतत् पूर्वं रामायणात् पूर्वं वैदिकवाङ्मये ऋग्वेदादिकं वर्जयित्वा किमपि अन्यत् पद्यमयं छन्दस्सु उपनिबद्धं किमपि नासीत्। पूर्वं वैदिकभाषायामेव गायत्री, उष्णिक्, बृहति, पङ्क्ति, जगति इत्यादि छन्दस्सु रचना भवति स्म। किन्तु त्रेतायाम् एकदा महर्षिः वाल्मीकिः समित् कुशादिकम् आनेतुं वनं गतवान्। तत्र क्रौञ्चमिथुनयोः एकम् अन्यतरं व्याधस्य बाणेन विद्धम्। तत् अयं महर्षिः दृष्टवान्। तदा क्रौञ्चविरहव्यथया व्याकुलीभूतं क्रन्दन्तं क्रौञ्चमिथुनम् अवलोक्य मुनेः मुखात् अकस्मादेव छन्दोमयी वाणी प्रादुर्बभूव। मा निषाद प्रतिष्ठां त्वमगमः शाश्वती समाः यत् क्रौञ्चमिथुनादेकमवधीः काममोहितम् इति। आदिकवेः वाल्मीकिमहर्षेः मुखात् निस्सृतः आदिमः श्लोकः अयम्। काव्यं कथम् उत्पद्यते इत्यपि कविना आदिकाव्ये प्रदर्शितं वर्तते। रामायणस्य आरम्भे वाल्मीकेः आश्रमे महर्षिः नारदः आगच्छति। महर्षिः वाल्मीकिः अस्मिन् लोके गुणवान् वीर्यवान् च पुरुषः कः इति नारदं पृच्छति। नारदः वदति दशरथपुत्रः राम एव तादृशः पुरुषः इति। रामकथां सम्पूर्णां वाल्मीकिं श्रावयति च नारदः। एवं नारदमुखात् रामकथां श्रुत्वा वाल्मीकिः सीतापरित्यागं विचिन्त्य नितरां दुःखितः भवति। सीतारामयोः द्वन्द्ववियोगः वाल्मीकेः मनसि शोकं जनयामास। एवं शोकाभिभूतः मुनिः स्नानार्थं यदा तमसा नदीं जगाम तदा तत्र तमसा तीरे व्याधेन विद्धं क्रौञ्चमिथुनात् एकं ददर्श। क्रौञ्चद्वन्द्ववियोगं दृष्ट्वा शोकसम्पूर्णमनसः कवेः मुखात् सः शोकः नाम वाल्मीकिमहर्षेः शोकः श्लोकरूपेण एवं रीत्या निर्जगाम। यदुक्तं पूर्वं श्लोकरूपेण तदेव मा निषादप्रतिष्ठाम् इत्यादि। हे निषाद, त्वं शाश्वतीः समाः प्रतिष्ठां मा अगमः यत् काममोहितं क्रौञ्चमिथुनात् एकम् अवधीः इति अन्वयः भवति। हे निषाद व्याध
त्वं शाश्वतीः समाः बहूनि वर्षाणि यावत् प्रतिष्ठां गम अगमः मा अगमः इत्यर्थः प्रतिष्ठां नैव प्राप्नुयाः यत् येन कारणेन काममोहितं कामपारवश्येन अन्योन्यम् आकृष्टं क्रौञ्चमिथुनात् एकं नाम क्रौञ्च क्रौञ्च्योः युगलयोः अन्यतरमित्यर्थः अवधीः जघान क्रौञ्चमिथुनयोः पुमांसमेव जघान इति रामायणे उक्तं भवति। तस्मात्तु मिथुनादेकं पुमांसं पापनिश्चयः जघान वैरनिलयो निषादः पश्यतो मुनेः इत्युक्तम्। अतएव निहतस्य सहचरी विरहकातरस्य क्रौञ्चस्य आक्रन्देन जनितः शोकः श्लोकरूपतया परिणतः इति युक्तं भवति। बाणाघातस्य अनन्तरं मरणपर्यन्तं यावान् कालः आसीत् तस्मिन् काले क्रौञ्चः मम मरणेन मे सहचरी एकाकिनी भविष्यति इति दुःखेन रुदितवान्। अयमेव क्रौञ्चद्वन्द्ववियोगजन्यः शोकः। रामकथायामपि सीतारामयुगलयोः विरहेण जातः द्वन्द्ववियोगजः शोक एव मुनेः मनसि पूर्णः आसीत्। इदानीं क्रौञ्चद्वन्द्ववियोगदर्शनेन असौ करुणस्थायिभावरूपः शोकः श्लोकरूपतया बहिः निरगच्छत्। यावत् पर्यन्तं मनः भावेन पूर्णं न भवति तावत् पर्यन्तम् असौ भावः बहिः न आगच्छति। तदेव उक्तं भट्टनायकेन यावत् पूर्णो न चैतेन तावन्नैव वमत्यमुम् इति। मरणसमये क्रौञ्चः यथा अरोदीत् तथा म्रियमाणं क्रौञ्चं दृष्ट्वा क्रौञ्ची अपि भ्रशम् अरोदीत्। रामायणे तदेवमुच्यते। तं शोणितपरीताङ्गं चेष्टमानं महीतले दृष्ट्वा क्रौञ्ची रुरोदार्ता करुणं खे परिभ्रमा। काव्यमीमांसायां राजशेखरेण उक्तं निषादनिहतसहचरीकं क्रौञ्चयुवानम् इति। तेन क्रौञ्ची एव अत्र निहता इति यद्वदन्ति तन्न युक्तम्। अत्र क्रौञ्च एव हतः न तु क्रौञ्ची। अत्र मुनेः शोकः श्लोकरूपेण परिणतः वर्तते। अतएव असौ तस्य शापः न व्याधं प्रति क्रोधेनैव शापो जायते। अपि च श्लोकेऽस्मिन् व्याधं प्रति यदि मुनेः शापः इति वर्तते इति चिन्तयामः तर्हि किम् अनेन शापेन जातं? किम् असौ व्याधः प्रतिष्ठाम् इच्छति स्म? व्याधः येन केनापि प्रकारेण जीविकां करोति, वृद्धावस्थां प्राप्य मृतः भविष्यति। अस्मिन् लोके प्रायः सर्वेषां व्याधानाम् एषा एव दशा भवति। परन्तु अनेन शापेन असौ व्याधः चिरप्रतिष्ठां प्राप्नोत्। त्वं प्रतिष्ठां मा अगमः इति शापः। चिरप्रतिष्ठा प्राप्तिः फलम्। एतत्तु विचित्रमेव। अत एव उच्यते अत्र कोऽपि शापः नास्ति इति। द्वन्द्ववियोगः प्रपञ्चगतिम् अवरुणद्धि।
अतः एष द्वन्द्ववियोगः निषादस्वरूपः वर्तते। अतः मुनिः तस्य द्वन्द्ववियोगरूपस्य निषादस्य लोके प्रतिष्ठा मा भवेत् इति अस्मिन् श्लोके वदति। अपि च अत्र मुनेः लौकिकः कश्चन शोकः। यदि अयं लौकिकः शोकः तर्हि मुनिरपि तद्दुःखेन दुःखितः स्यात्, परं मुनेः हृदयात् करुणस्थायिभावात्मकः शोक एव श्लोकरूपतया निरगच्छत्। महाकविः कालिदासः अपि रघुवंशस्य 14 सर्गे इमां घटनां स्मरति। तामभ्यगच्छद् रुदितानुसारी मुनिः कुशेध्मा हरणाय यातः निषादविद्धाण्डजदर्शनोत्थः श्लोकत्वमापद्यत यस्य शोकः इति। एवम् आदिकाव्ये रामायणे वाल्मीकिमुनेः शोकः श्लोकत्वमागतः इति आनन्दवर्धनाचार्येण विवरणं कृतमस्ति।